शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम् तिमिरपटलरुद्धे वने बाहुः प्रलम्बते शून्यम् विदीर्णवलयस्य खण्डम् कण्ठे निगृहीतं क्रन्दनम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं रथचक्रेषु भ्रमणं नयनयो अश्रुप्रवाह हस्तप्रसार्यते पृष्ठतः प्रकाशकणानाम् अनुसोरणम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् सर्वलोकैकनाथम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम् तिमिरपटलरुद्धे वने बाहुः प्रलम्बते शून्यम् विदीर्णवलयस्य खण्डम् कण्ठे निगृहीतं क्रन्दनम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं रथचक्रेषु भ्रमणं नयनयो अश्रुप्रवाह हस्तप्रसार्यते पृष्ठतः प्रकाशकणानाम् अनुसोरणम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् सर्वलोकैकनाथम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम् तिमिरपटलरुद्धे वने बाहुः प्रलम्बते शून्यम् विदीर्णवलयस्य खण्डम् कण्ठे निगृहीतं क्रन्दनम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम्
गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं रथचक्रेषु भ्रमणं नयनयो अश्रुप्रवाह हस्तप्रसार्यते पृष्ठतः प्रकाशकणानाम् अनुसोरणम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् सर्वलोकैकनाथम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम् तिमिरपटलरुद्धे वने बाहुः प्रलम्बते शून्यम् विदीर्णवलयस्य खण्डम् कण्ठे निगृहीतं क्रन्दनम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं रथचक्रेषु भ्रमणं नयनयो अश्रुप्रवाह हस्तप्रसार्यते पृष्ठतः प्रकाशकणानाम् अनुसोरणम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् सर्वलोकैकनाथम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम् तिमिरपटलरुद्धे वने बाहुः प्रलम्बते शून्यम् विदीर्णवलयस्य खण्डम् कण्ठे निगृहीतं क्रन्दनम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं रथचक्रेषु भ्रमणं नयनयो अश्रुप्रवाह हस्तप्रसार्यते पृष्ठतः प्रकाशकणानाम् अनुसोरणम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्
सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम्। तिमिरपटलरुद्धे वने बाहुः प्रलम्बते शून्यम्। विदीर्णवलयस्य खण्डम् कण्ठे निगृहीतं क्रन्दनम्। विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं। लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं। रथचक्रेषु भ्रमणं नयनयो अश्रुप्रवाह। हस्तप्रसार्यते पृष्ठतः प्रकाशकणानाम् अनुसोरणम्। वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम्। तिमिरपटलरुद्धे वने बाहुः प्रलम्बते शून्यम्। विदीर्णवलयस्य खण्डम् कण्ठे निगृहीतं क्रन्दनम्। विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं। लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं। रथचक्रेषु भ्रमणं नयनयो अश्रुप्रवाह। हस्तप्रसार्यते पृष्ठतः प्रकाशकणानाम् अनुसोरणम्। वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम्। तिमिरपटलरुद्धे वने बाहुः प्रलम्बते शून्यम्। विदीर्णवलयस्य खण्डम् कण्ठे निगृहीतं क्रन्दनम्। विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम्।
विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं रथचक्रेषु भ्रमणं नयनयो अश्रुप्रवाह हस्तप्रसार्यते पृष्ठतः प्रकाशकणानाम् अनुसोरणम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् सर्वलोकैकनाथम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम् तिमिरपटलरुद्धे वने बाहुः प्रलम्बते शून्यं विदीर्णवलयस्य खण्डम् कण्ठे निगृहीतं क्रन्दनम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं रथचक्रेषु भ्रमणं नयनयो अश्रुप्रवाह हस्तप्रसार्यते पृष्ठतः प्रकाशकणानाम् अनुसोरणम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् सर्वलोकैकनाथम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम् तिमिरपटलरुद्धे वने बाहुः प्रलम्बते शून्यं विदीर्णवलयस्य खण्डम् कण्ठे निगृहीतं क्रन्दनम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं रथचक्रेषु भ्रमणं नयनयो अश्रुप्रवाह हस्तप्रसार्यते पृष्ठतः प्रकाशकणानाम्
विष्णुं भवभयहरं सर्वलोकैकनाथं सर्वलोकैकनाथम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम् तिमिरपटलरुद्धे वने बाहुः प्रलम्बते शून्यम् विदीर्णवलयस्य खण्डम् कण्ठे निगृहीतं क्रन्दनम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं रथचक्रेषु भ्रमणं नयनयो अश्रुप्रवाह हस्तप्रसार्यते पृष्ठतः प्रकाशकणानाम् अनुसोरणम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं सर्वलोकैकनाथम्